प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पति तौ वृचोतविरवः तस्या फलानि तपसा नुदन्तु यान्तरायाश्च बाह्यलक्ष्मी। उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽतिराष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां मुरारसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहो बहवे श्रियाम्। मनसः काममाकूतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्यामहिषी श्रियतां यश कर्दमेन प्रजा भूता महिषं भव कर्दमा। श्रियं वासय मे कुले मातरं पद्मालिनीम् आपः सृजन्तु विश्वानि जिगलित वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आरद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं दामश्रं पुरुषाणहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रमोदिनीं श्रियं देवीमुपहवे श्रीमादेवी तां सुस्मितां हिरण्यप्रकारां मार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियां चन्द्रां प्रभासां यस्यां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मने शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां तां वृणे। यः शुचि प्रयतो भूत्वा जुहुयाज्जानमन्वहं सूक्तं पञ्चदशरसं च श्रीकामा सततं जपेत्। ॐ लक्ष्मी च विद्महे विष्णुपत्नीश्च धीमहि तन्नो लक्ष्मी प्रचोदयात्। कात्यायनी च विद्महे कन्याकुमारी च धीमहि तन्नो शक्तिः प्रचोदयात्। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। धूपम् आघ्रापयामि, प्रत्यक्षदीपं दर्शयामि, हस्तप्रक्षालनपूर्वकं नैवेद्यम्। ॐ अन्नपतिर्यनो देयनमेव शुचमेणः प्रपदातार तारिखौर्जन्नो देहि द्विपदे चतुष्पदे। नैवेद्यं सुस्वादु नैवेद्यं निवेदयामि। नैवेद्यान्ते आचमनीयजलं समर्पयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ समानाय स्वाहा, ॐ उदानाय स्वाहा। मध्यैर्मध्ये पानीयम्, उत्तरार्पूषणं, हस्तप्रक्षालनं, मुखप्रक्षालनं, क्रोधवर्धनार्थे चन्दनं समर्पयामि। ॐ इदं फलं मया देव स्थापितं पुरतस्तव, तेन मे सफलावाप्तिर्भवेत् जन्मनि जन्मनि। हिरण्यगर्भगर्भस्थं हेमबीजविभावसु अनन्तपुण्यफलदः मतः शान्तिं प्रयच्छ मे। कृताया पूजाया साधुपुण्यार्थे द्रव्यदक्षिणां समर्पयामि, नमस्करोमि। ॐ शक्रादया सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टवो प्रणतिनां ग्रसिरोदरासा। वाग्भिप्रहर्षपुलकोद्गमचारुदेहा देव्यायया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या कामम्बिकामखिलदेवमहर्षिपूजा भक्तानतास्मभि ददातु शुभानिशाना यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तुमरं वरं च सा चण्डिकाखिलजगत्परिपालनाय नासाय चाशुभभयस्य मतिं करोति या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धि श्रद्धा सतां कुलजनां प्रभवस्य लज्जा तां त्वां नतात्म परिपालय देवि विश्वाम् वंशी विभूषितकराणवनीरदाभा पीताम्बराद् अरुणबिम्बपरादरुष्टा पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रा कृष्णात् परं किमपि तत्त्वमहं न जाने। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः। दिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि। बोले जगदम्बे मैया की जय। बालकृष्ण भगवान की जय। राधा रानी सरकार की जय। नमः पार्वती पतये हर हर महादेव।